हरिः ॐ ॐ सहस्रशीर्षपुरुषः सहस्राक्षः सहस्रपात् स भूमिर्गुं सर्वतस्पृतवात्यतिष्ठदशाङ्गुलं पुरुष एवेदघुं सर्वं यद्भूतं यच्च भाव्यं उतामृतत्वशेषाणो यदन्येनातिरोहति एतावानस्य महिमातो ध्यायांश्च पुरुषः पादोस्य विश्वा भूतानि त्रिपादस्य मृतं दिवि त्रिपादूर्ध्व उदेत्पुरुषः पादोष्येह भवद्पुनः ततो विघ्नं व्यकरामत्शासना न जने अभिततो विराडजायत विराजो अधिपुरुषः स जातो अत्यरिच्यत पश्चात् भूमिमधो पुरः तस्माज्जगनात् सर्वभूताः संभृतं प्रेखदाज्यं पशुस्तांश्चकरे वायव्यानारण्याग्राम्याश्च ये तस्माज्जगनात् सर्वभूतरेचाः सामानि जगनीरे छन्दागुंसि जगनीरे तस्माद्यजुस्तस्मादजायत तस्मादस्वा अजायन्त जेके यो भयादताः गावोह जगनीरे तस्माज्जात अजावयाः तं जगनं बर्हिषि प्रोक्षन् पुरुषन् जातमग्रताः तेन देवा यजन्त सद्य रेखयश्च ये यत्पुरुषं व्यदधुः कतिधा व्यकल्पयन्नामुखं किमस्यासीत् किं बाहु किमुरुपादा उच्येते ब्राह्मणोऽस्य मुखमासीद् बाहुराजन्यः कृतः ऊरु तदस्य जद्वेश्यः पदव्यां गुशूद्रो अजायत चन्द्रमा मनसो जातश्चक्षोः सूर्यो अजायत श्रोत्राद्वायुश्च प्राणश्च मुखादग्निरजायत नाभ्यासीदन्तरिक्षगुं शिष्णोर्द्योः समवर्तत पदव्यां भूमिर्दिशाः श्रोत्रा तथा लोका अकल्पयन् यत्पुरुषेण हविषा देवा जग्नमतन्वत वसन्तोऽस्यासीद्राज्यं ग्रीष्म इदमः शरदतिः सप्तास्यासन् परिधयस्त्रीः सप्तसमिदाः कृताः देवा यज्ञन्तन्वाना अबध्नन् पुरुषं वसुं जग्नेन जग्नमयजन्त देवा स्तानि धर्माणि प्रथमान्यासन् ते हनाकं महिमानः सचन्द यत्र पूर्वे साद्याः सन्ति देवाः।